छत्रबुद्धि विनादाय दीपर्ज्योतिर्नमोस्तुते दीप महालक्ष्मी अंबिकायै नमः। नमोस्तुते महामाये श्रीपीठे स्वरभूजिते संकचक्र गदा अस्ते महालक्ष्मीर्नमोस्तुते या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दीपरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम सिंदूरारुण विग्रहां गृणयनां माणिक्यमौलीस्फुरते तारानाजकशेखरास्मितमुखे मापेन वक्षोरुहां पाणिभ्यां पणिपूर्णरत्नदशकं रक्तोद्फलं बिभ्रति सौम्यां रक्तकटस्थ रक्तधरणां ध्यायेत् परामम्बिकां दीपमहालक्ष्मीम्बिकायै नमः। हिरण्यवर्णां हरिणीं सुवर्णरथदस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देजं गामस्वं पुरुषानगम् अश्वपूर्वारदमद्यामस्तिनाथ प्रबोधिनीं श्रियं देवी मुहक्वदे श्रीर्मा देवी रुजदां कां सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं क्लिप्तां दर्पदन्तीं पद्मे स्थितां पद्मवर्णां तां विहोपक्वदे श्रियं चन्द्रां प्रभासां सदा ज्वलन्तीं श्रियं लोके देवदुट्टां उदारां तां पद्मिनीं चरणमहं प्रपद्ये लक्ष्मीर्मेणस्य दां त्वां वृणे आदित्यवर्णे तपसोजिरादो वनस्तभिस्तव वृक्षोद बिल्वः तस्य फलानि तपतानि तन्तुमायान्तरादास्तभाग्याः लक्ष्मीः उपैदुमां देवदग कीर्तिस्तमनिनादग प्रादुर्बोधोऽस्मिरार्धेऽस्मिन् कीर्तिमर्दिं ददातु मे क्षुप्पिपादामलाञ्जयकामलक्ष्मीर्नाथजाम्यहम् अबोधिमतप्रत्युञ्जदर्वान्निर्नतमे गृहात् गन्धद्वारां दुरादृढा नित्यपुट्टां गरीषणीः ईश्वरी सर्वभूतानां तामिहोपक्वदे श्रियम्। मनसर्गा ममागोतिं वादश्षठ्यमदेमहे पशूनां रूपमन्नस्समजे श्रीस्रजनामिडः कर्दमेन प्रजा भूतामिजितं भवकर्दमा सृजं वाडनमे कुले मातरं पद्ममालिनीं आपस्तदन्तदत्तानि दिक्लीतवदमे गृहे निजदेवी मातरग्सृजं वाडनमे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां विष्करणीं मिष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वाहा नित्यं पुरुषानगं महादेव्येन विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। यस्तुति प्रजतो भूत्वा जुहियादाः यमन्वगं सूक्तं पञ्चदशसञ्च श्रीकामस्ततं जपेत् पद्मानने पद्मवूरो पद्माक्षी पद्मसम्भवे तन्मे पसति पद्मा